ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। अथ नवमोऽध्यायः। श्री भगवान उवाच। श्री भगवान उवाच। इदं तु ते गुह्यतमम्। इदं तु ते गुह्यतमम्। प्रवक्ष्याम्यनसूयवे। प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितं। ज्ञानं विज्ञानसहितं। यज्ञात्वा मोक्षसे शुभात्। यज्ञात्वा मोक्षसे शुभात्। श्री भगवान उवाच। इदं तु ते गुह्यतमम्। प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितं। यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यम्। राजविद्या राजगुह्यम्। पवित्रमिदमुत्तमम्। पवित्रमिदमुत्तमम्। प्रत्यक्षावगमन् धर्म्यम्। प्रत्यक्षावगमन् धर्म्यम्। सुसुखं कर्तुमव्ययम्। सुसुखं कर्तुमव्ययम्। राजविद्या राजगुह्यम्। पवित्रमिदमुत्तमम्। प्रत्यक्षावगमन् धर्म्यम्। सुसुखं कर्तुमव्ययम्। अश्रद्धदाना पुरुषाः। अश्रद्धदाना पुरुषाः। धर्म्यस्यास्य परन्तप। धर्म्यस्यास्य परन्तप। अप्राप्यमान् निवर्तन्ते। अप्राप्यमान् निवर्तन्ते। मृत्युसंसारवर्त्मनि। मृत्युसंसारवर्त्मनि। अश्रद्धधाना पुरुषाः। धर्म्यस्यास्य परन्तप। अप्राप्यमान् निवर्तन्ते। मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं। मया ततमिदं सर्वं। जगदव्यक्तमूर्तिना। जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि। मत्स्थानि सर्वभूतानि। न चाहन्तेष्वस्थितः। न चाहन्तेष्वस्थितः। मया ततमिदं सर्वं। जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि। न चाहन्तेष्वस्थितः। न च मत्स्थानि भूतानि। न च मत्स्थानि भूतानि। पश्य मे योगमैश्वरम्। पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थः। भूतभृन्न च भूतस्थः। ममात्मा भूतभावनः। ममात्मा भूतभावनः। न च मत्स्थानि भूतानि। पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थः। ममात्मा भूतभावनः। यथाकाशस्थितो नित्यं। यथाकाशस्थितो नित्यं। वायुः सर्वत्र गो महान्। वायुः सर्वत्र गो महान्। तथा सर्वाणि भूतानि। तथा सर्वाणि भूतानि। मत्स्थानित्युपधारय। मत्स्थानित्युपधारय। यथाकाशस्थितो नित्यं। वायुः सर्वत्र गो महान्। तथा सर्वाणि भूतानि। मत्स्थानित्युपधारय। सर्वभूतानि कौन्तेय। सर्वभूतानि कौन्तेय। प्रकृतिं यान्ति मामिकाम्। प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि। कल्पक्षये पुनस्तानि। कल्पादौ विसृजाम्यहम्।
कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवस्तभ्य प्रकृतिं स्वामवस्तभ्य विसृजामि पुनः पुनः विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् अवशं प्रकृतेर्वशात् प्रकृतिं स्वामवस्तभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय निबध्नन्ति धनञ्जय उदासीनवदासीनम् उदासीनवदासीनम् असक्तन्तेषु कर्मसु असक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् सूयते सचराचरम् हेतुनानेन कौन्तेय हेतुनानेन कौन्तेय जगद्विपरिवर्तते जगद्विपरिवर्तते मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढाः अवजानन्ति मामूढाः मानुषीं तनुमाश्रितम् मानुषीं तनुमाश्रितम् परं भावमजानन्तः परं भावमजानन्तः मम भूतमहेश्वरम् मम भूतमहेश्वरम् अवजानन्ति मामूढाः मानुषीं तनुमाश्रितम् परं भावमजानन्तः मम भूतमहेश्वरम् मोगाशामोगकर्माणः मोगाशामोगकर्माणः मोगज्ञानाविचेतसः मोगज्ञानाविचेतसः राक्षसीमासुरीं चैव राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः प्रकृतिं मोहिनीं श्रिताः मोगाशामोगकर्माणः मोगज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते
सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा बहुधा विश्वतोमुखम् ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञः स्वदाहमाह औषधम् मन्त्रोऽहमहमेवाज्यम् अहम् अग्निरहं हुतम् अहं क्रतुरहं यज्ञः स्वदाहमाह औषधम् मन्त्रोऽहमहमेवाज्यम् अहम् अग्निरहं हुतम् पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपाः यज्ञैरिष्ट्वा स्वर्गतिं प्राप्तयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तन्भूत्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः
गतागतं काम कामा लभन्ते गतागतं काम कामा लभन्ते ते तन्भूत्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं काम कामा लभन्ते अनन्याश्चिन्तयन्तो माम् अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो माम् ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ताः येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् यजन्त्यविधिपूर्वकम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च भोक्ता च प्रभुरेव च न तु मामभिजानन्ति न तु मामभिजानन्ति तत्त्वेन तस्य वन्ति ते अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तस्य वन्ति ते यान्ति देवव्रता देवान् यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि माम् यान्ति मद्याजिनोऽपि माम् यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयम् पत्रं पुष्पं फलं तोयम् यो मे भक्त्या प्रयच्छति यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः अश्नामि प्रयतात्मनः पत्रं पुष्पं फलं तोयम् यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्म बन्धनैः मोक्षसे कर्म बन्धनैः संन्यासयोगयुक्तात्मा संन्यासयोगयुक्तात्मा
विमुक्तो माम उपैष्यसि विमुक्तो माम उपैष्यसि शुभाशुभ फलैरेवं मोक्षसे कर्म बंधनैः संन्यासयोग युक्तात्मा विमुक्तो माम उपैष्यसि समोहं सर्वभूतेषु समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् मयि ते तेषु चाप्यहम् समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत्सु दुराचारः अपि चेत्सु दुराचारः भजते माम् अनन्यभाक् भजते माम् अनन्यभाक् साधुरेव समन्तव्यः साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः सम्यक् व्यवसितो हि सः अपि चेत्सु दुराचारः भजते माम् अनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा क्षिप्रं भवति धर्मात्मा शश्वच्चान्तिं निगच्छति शश्वच्चान्तिं निगच्छति कौन्तेय प्रतिजानीहि कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति न मे भक्तः प्रणश्यति क्षिप्रं भवति धर्मात्मा शश्वचान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य मां हि पार्थव्यपाश्रित्य तेऽपि स्युः पापयोनयः तेऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः स्त्रियो वैश्यास्तथा शूद्राः स्तेऽपि यान्ति परां गतिं स्तेऽपि यान्ति परां गतिं मां हि पार्थव्यपाश्रित्य तेऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः स्तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणा पुण्याः किं पुनर्ब्राह्मणा पुण्याः भक्ता राजर्षयस्तथा भक्ता राजर्षयस्तथा अनित्यम् असुखं लोकम् अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् इमं प्राप्य भजस्व माम् किं पुनर्ब्राह्मणा पुण्याः भक्ता राजर्षयस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तः मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः आत्मानं मत्परायणः मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः. In the Srimad Bhagavad Gita, in the 18th chapter, Lord Krishna says this, 18:71. Shraddhavananasuyascha Shrinuyadapi yo narah Sopi muktas shubhal lokan
prapnuyat punya karmanam. Let's see the meaning. The person who has trust in this Shastra and who does not find fault with the Shastra, even if he merely listens to this teaching. Let me repeat again. Even if he merely listens to this teaching, he also on death would gain the auspicious worlds of those who do good karmas. Which means just listening to the Srimad Bhagavad Gita is a good karma. So, please subscribe to my YouTube channel, Gita Reciting at Your Convenience. And more importantly, please like and share this video, because you could be instrumental in helping somebody add a good karma in their account somewhere around the world. Hare Krishna.